దశకము 27. ఛందస్సు ప్రహర్షిణి. దుర్వాసాసురవనితాప్తదివ్యమాల్యం శక్రాయ స్వయముపదాయ తత్ర భూయః నాగేంద్రప్రతిమృతితేషశాపశక్రం కాక్షాంతిస్వదితరదేవతాంశజానాం శాపేన ప్రथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथोधौ विनिहितसर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोस्सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेनाम् अम्भोदेः कुहरगतेन वश्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्मे झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् आभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्. नारायण अखिलगुरो भगवन्नमस्ते.